अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। नेशनल हेराल्ड केस इत्येतस्मिन् प्रकरणे सोनिया राहुल गान्धिनौ बलात् आरोपित्वेन सिद्धौ। देशे अद्य कांग्रेस दलस्य प्रदर्शनं, भाजपा इति दलस्य गान्धी परिवारम् आलक्ष्य वाक्प्रहारः। नव वक्फ विधेः विरोधस्य प्रारूपनिर्माणाय मुफ्ती मौलवी इत्येतैः समम् अद्य ममता बैनर्जी इत्येतस्याः मेलनम्। मुर्शिदाबाद स्थले हिंसाचारे मृतानां हिन्दूनां स्मरणे भाजपा इति दलम् आचरिष्यति शहीद इति दिवसम्। संशोधितस्य वक्फ विधेः विरोधे पञ्जीकृतासु याचिकासु शीर्षन्यायालये अद्य भवेत् वादश्रवणम्। विधिः राजनीत्या प्रेरितः किरेन रिजिजू इत्येषः कथितवान्, मुस्लिम समाजस्य कल्याणाय अस्ति वक्फ इत्येषः विधिः। स्वीयां देशस्थितिं पश्येत् पाकिस्तानदेशः। वक्फ विधिम् आलक्ष्य प्रकाशिते वक्तव्ये भारतेन प्रदत्तं प्रत्युत्तरम्। भारतस्य आन्तरिकप्रकरणेषु हस्तक्षेपं नैव कुर्यात् पाकिस्तानदेशः। अन्ते तावत् संयुक्तराज्य अमेरिका चीन देशयोः मध्ये वाणिज्यिक करसम्बद्धः संघर्षः जायमानः। व्हाइट हाउस इत्यनेन कथितं यत् संयुक्तराज्य अमेरिका देशेन समं वार्तायै चीन देशेन एव पदक्रमः उत्थापनीयः भविष्यति। तावत् कैनेडा देशं विरुध्यापि ट्रम्प इत्येतस्य यथावस्थः निर्णयः। इदानीं वार्ताः विस्तरेण। नेशनल हेराल्ड वित्तीय अभिनियमितता प्रकरणे प्रवर्तन निदेशालयः कांग्रेस दलस्य वरिष्ठनेत्रीं सोनिया गान्धिनं तत्पुत्रं कांग्रेस नेतारं राहुल गान्धिनम् आरोपित्वेन अवर्णयत्। मंगलवासरे प्रवर्तन निदेशालयः प्रकरणे एतस्मिन् आरोपपत्रं प्रास्तौत्, यत्र हि सैम पित्रोदा, सुमन दुबे इत्येनं समेत्य नैकेषां कांग्रेस नेतॄणां नामानि सम्मिलितानि सन्ति। प्रवर्तन निदेशालयद्वारा प्रस्तुतम् आरोपपत्रं निध्याय राउस एवेन्यू न्यायालये अस्य मासस्य 25 दिनाङ्के वादश्रवणं भविष्यति। कांग्रेस दलस्य आरोपान् आलक्ष्य भाजपा इति दलस्य प्रतिक्रिया समागता। भाजपा प्रवक्ता सुधांशु त्रिवेदी उक्तवान् यत् प्रवर्तन निदेशालयद्वारा सोनिया गान्धिनः राहुल गान्धिनश्च नामानि आरोपपत्रे पूर्णतया विध्यनुगुणं स्तः। कांग्रेस दलेन अवधातव्यं यत् अयं विषयः अस्य शताब्दस्य 12 वर्षे समारब्धः अस्ति, अपि च एकया जनहितयाचिकया दिल्ली उच्चन्यायालये 13-2000 अक्टोबर मासे वादश्रवणं प्रारब्धम् आसीत्। प्रकरणमिदं तदा आरब्धं यदा मोदी प्रशासनं नैव निर्मितङ्गतम् आसीत्। संशोधितस्य वक्फ विधेः विरोधे पञ्जीकृतासु याचिकासु शीर्षन्यायालये अद्य वादश्रवणं भवेत्। कांग्रेस दलम् इदं कार्यजातं राजनीत्या प्रेरितम् उदीरयत्। केन्द्रीय मन्त्री किरेन रिजिजू इत्येषः कथितवान् यत् मुस्लिम समाजस्य कल्याणाय वक्फ विधिः निर्मितः अस्ति। नव वक्फ विधेः विरोधस्य प्रारूपनिर्माणाय मुफ्ती मौलवी इत्येतैः समम् अद्य पश्चिमबङ्गालस्य मुख्यमन्त्रिणः ममता बैनर्जी इत्येतस्याः मेलनं सुनिश्चितम् अस्ति। मुर्शिदाबाद स्थले हिंसाचारे मृतानां हिन्दूनां स्मरणे भाजपा इति दलं हौतात्म्य दिवसम् अद्य आचरेत्। वक्फ संशोधन विधिं समुचितं प्रतिपादयन् केन्द्रीयाल्पसंख्यक प्रकरण मंत्री किरेन रिजिजू इत्येषः कोच्चि नगरे उक्तवान् यत् भूमिः अस्माकं कृते बहुमूल्या अस्ति। अतः अस्माभिः नियतः यत् भारते कोऽपि कस्यापि भूमिं बलात् नैव ग्रहीतुं शक्नोति। एतदर्थं न कथमपि प्रावधानं भवेत्। रिजिजू इत्येषः एतदपि उक्तवान् यत् वक्फ संशोधन विधिः मुस्लिम मतावलम्बिनां विरोधे नैव, प्रत्युत अतीते कृतङ्गतानां त्रुटीनां परिष्काराय अथ जनेभ्यः न्यायप्रदानाय अस्ति। We brought this amendment for the provisions which were there in the 1995
Waqf Act, which had given unprecedented powers and authorities to the Waqf boards, to the thousands and thousands of people who have lost their rightful claim, their ownership on their particular lands. This is not related to or targeted to Muslim alone. We are here to correct the mistakes done in the past and to provide justice to the needy people. तत्रैव केन्द्रीयमन्त्री किरेन् रिजिजू इत्येषः एतदपि उक्तवान् यत् पश्चिमबङ्गालस्य मुख्यमन्त्री राज्ये संसदा पारितं विधिं नैव प्रवर्तयति चेत् राज्यस्य विधिव्यवस्था शिथिला भविष्यति. Disturbing is the chief minister is visibly inciting the violence. If chief minister herself is telling the people to protest, if chief minister is telling that she will not follow the act passed by the parliament, this amounts to inciting violence. Remember, law and order is a state subject. Now the chief minister who is in charge of the law and order incites violence, it is trouble for himself or herself. After all, she has to contain and maintain the law and order. वक्फ संशोधन अधिनियमम् आलक्ष्य पाकिस्तान द्वारा कृता आलोचना भारतेन कठोरतया प्रत्युत्तरिता. विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः लिखितवान् यत् वक्फ अधिनियमः भारतस्य संसदा अभ्युपगतम् अस्ति. सः पाकिस्तानस्य टिप्पणीम् इमां भारतस्य आन्तरिकप्रकरणेषु हस्तक्षेपत्वेन उदीरयत्. कथितवान् यत् पाकिस्तानेन स्वीयं चरित्रं द्रष्टव्यम्. पाकिस्तान देशस्य इयं टिप्पणी पूर्णतया निहितस्वार्थैः प्रेरिता, पूर्णतया निराधारा च अस्ति. भारतं स्पष्टतया उक्तवत् यत् पाकिस्तानम् अन्येभ्यः उपदेशात् पूर्वं स्वीये देशे अल्पसंख्यकानां स्थितिः अवलोकनीया, यत्र तेषां सुरक्षा अधिकाराश्च अनवरतं सङ्कटाग्रस्ताः सन्ति. ग्लोबल इमाम काउंसिल इत्येतस्य परिषदः सदस्यः मोहम्मद तौहीदी इत्येषः उक्तवान् यत् अहं मन्ये वक्फ बोर्ड इत्येतेन मण्डलेन इस्लाम मुस्लिमान् समाज मानवतायाः च सेवायै ध्यानम् अवधार्यम्. असौ पुनरपि कथितवान् यत् वक्फ मण्डलैः विधेः अनुपालनपुरस्सरम् एतत् चिन्तनीयं यत् धार्मिकसमुदायः कथं समावेशि समाजस्य निर्माणे सुष्ठु योगदानं कर्तुं शक्नोति. I believe that a Waqf board should be focused on serving Islam and Muslims and society and humanity as we have them in the UAE. Firstly, law-abiding with a positive outlook on how religious communities can operate and serve society. तत्रैव वक्फ संशोधन विधेः विरोधे पश्चिमबङ्गालस्य मुर्शिदाबाद स्थले दुरापादितायां हिंसायां हरगोविन्ददासस्य चन्दनदासस्य च मृत्युः सञ्जाता. आरक्षिबलेन हत्यायाः मुख्यारोपी निगडितः. अवधेयं यत् साम्प्रतं यावत् तत्र दुरापादितेषु हिंसाप्रकरणेषु सम्मिलिताः 23,200 जनाः आरक्षिभिः निगृहीताः. तत्रैव वक्फ संशोधनाधिनियम विषये देशस्य मुस्लिम मतावलम्बिनां समर्थनमपि प्राप्नोति. मुस्लिम समुदायस्य कथनमस्ति यत् वक्फ मण्डले अनेकाः समस्याः आसन् येन मुस्लिम समुदायः तेन साक्षात् लाभं नैव प्राप्नोति स्म. कतिपयजनाः वक्फ मण्डलस्य सम्पत्तेः अनुचितं प्रयोगं कुर्वन्ति स्म, न तान् कोऽपि निषेधयति स्म. परं प्रशासनस्य हस्तक्षेपकारणेन इदानीं मुस्लिम समुदायः स्वीयाधिकारं प्राप्स्यति. मैं तो इस बोर्ड के बिल के लिए हृदय से अल्पसंख्यक मामले के मंत्री किरेन रिजिजू का बहुत बहुत धन्यवाद करता हूं, जो उन्होंने जेपीसी के माध्यम से इस बिल में कम से कम नहीं तो 30 से 40 बैठकें करके इस बिल में जो भी त्रुटियां थी उसका समाधान खोज के एक मुस्लिम समाज के हित के लिए काम करने के लिए जो एक कमेटी बनाई जा रही है आगे भविष्य में, जिसमें महिलाओं का भी समायोजन होगा और जो उनकी भागीदारी जब बढ़ेगी समाज के हित में जो उनकी ज़रूरतें होंगी उसकी पूर्ति के लिए भारतीय जनता पार्टी जो बिल लेके आई है इसका बहुत बहुत मुस्लिम समाज आभार व्यक्त करती है. एनएचआरसी इत्येतस्य राष्ट्रीय मानवाधिकारायोगस्य एकं दलं पश्चिमबङ्गालस्य मुर्शिदाबाद जनपदे दुरापादितायाः हिंसायाः अन्वेषणार्थं यात्रां करिष्यति. तावत् दलमिदं सप्ताहत्रये आयोगं प्रति स्वीयं प्रतिवेदनं प्रस्तोष्यति.
एषः निर्णयः वक्फ विधेः विरोधे जातां हिंसाम् आलक्ष्य गृहीतः गतः, यत्र जनत्रयं मृत्युमुपगतम् अथ अनेके जनाः व्रणिताः जाताः। तावत् मुर्शिदाबाद स्थले हिंसायाः अनन्तरं राष्ट्रीय मानवाधिकारायोगेन प्रतिदेवना प्राप्ता आसीत्। केन्द्रीय कृषि कृषक कल्याण ग्रामीण विकास मंत्री शिवराज सिंह चौहानः श्वः एप्रिल मासस्य 17 दिनाङ्के ब्राजील देशस्य ब्रासीलियायां समायोज्यमाने ब्रिक्स समूहस्य कृषिमन्त्रिणां 15 उपवेशने सहभागितां करिष्यति। एतस्मिन् उपवेशने ब्राजील, रूस, भारत, चीन, दक्षिण अफ्रीका, सऊदी अरब, मिस्र, संयुक्त अरबामीरात, इथोपिया, इंडोनेशिया, ईरान चेति राष्ट्राणि समेत्य ब्रिक्स सदस्यदेशानां कृषिमन्त्रिणः वरिष्ठाधिकारिणश्च सहभागितां करिष्यन्ति। कृषिमन्त्री स्वीयामस्यां यात्रायां ब्राजील देशस्य कृषि पशुधन मन्त्रिणं कार्लोस हेनरिक बैकेटा फेव्रो इत्येनम् अथ च कृषिविकासमन्त्रिणं लुईस पाउलो टेक्सेरा इत्येनं सम्मिल्य उपवेशनानि कुर्यात्। केन्द्रीयमन्त्री प्रमुखैः ब्राजील देशीयैः कृषिव्यवसाय समवायानां प्रमुखैः वनस्पति तैलोद्योग संघस्य प्रतिनिधिभिः साकं चर्चाः विदध्यात्। पर्यावरण संरक्षण सम्बन्धे जागरूकतां वर्धयितुं मातृत्वं च समामानयितुम् इति उद्देश्येन असौ एक पेड़ मां के नाम इत्यभियानस्य अन्तर्गतं ब्रासीलियायां भारतीय दूतावासे वृक्षारोपणाभियाने अपि सहभागितां करिष्यति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।